ननु वाक्यार्थस्यापूर्वत्वात् तत्र दण्डः नास्ति किल वाक्यार्थस्यापूर्वत्वात् कथं तत्र शक्तिग्रहः इत्याशङ्क्य आह। इदानीं कारिकास्वरूपं हरेवेत्यादि दृष्ट्वा च वाक्यस्फोटं विनिश्चिनु इति वाक्यस्फोटः इति कश्चन विद्यते इत्यत्र किं प्रमाणम् इति पृष्टे हरेव इत्यादि दृष्ट्वा हरेव इति प्रयोगः विद्यते। तस्मात् प्रयोगात् अर्थबोधः च भवति। पश्यतु, इतः पूर्वम् उक्तवान् न जाने अहं। हरेव इत्यत्र इदानीं यदि केवलं पदस्फोटः एव अङ्गीक्रियते इत्युक्ते अयम् अभिप्रायः, पदं विद्यते, पदस्य पदार्थे शक्तिः विद्यते इति एतदेव अङ्गीक्रियते। एवञ्च वाक्यस्य वाक्यार्थे शक्तिः इति एतत् नाङ्गीक्रियते। यदि एवम् अस्ति स्थितिः तदानीं किं भवति? वाक्ये यदि अपूर्वं किञ्चित् अनुभूयते, अपूर्वः कश्चन भागः, ध्वनिभागः, शब्दभागः अनुभूयते। अपूर्वः इत्युक्ते तत्र पदस्य पदार्थे शक्तिः विद्यते इति तादृशग्रहः विद्यते किल। तत्र यदि अननुभूतः कश्चन वाक्ये अनुभूयते तर्हि तस्मात् बोधः एव न भवेत्। उदाहरणं पश्यतु, वाक्यमेव सत्यं, पदमेव सत्यं, पदस्य पदार्थे एव शक्तिः, पदार्थे पदस्य एव शक्तिः इति एतदेव यदि अङ्गीक्रियते तर्हि पदेषु हरे इति पदम् अस्ति, पदेषु अव इति पदमपि अस्ति। हरे इति पृथक् पदं शृणुमः, तस्य पदस्य हरिसम्बोधनरूपे अर्थे शक्तिः विद्यते इति अनुभवः अस्ति। अस्तु, अव इत्यस्य तावत् मां रक्ष इत्यस्मिन् अर्थे शक्तिः विद्यते इति अनुभूयते, तत् सत्यम्। हरे माम् अव इत्युक्ते तत्र क्लेशः नास्ति। हरे इति पदं पृथक् अनुभूतं पदशक्तिकाले, माम् इत्यपि पृथक् अनुभूतं पदम्, अव इत्यपि अनुभूतं, तत् तथैव व्यस्ततया पृथक् पृथक् यानि पदानि श्रुतानि तानि एव पदानि वाक्ये अपि अनुभूयन्ते, श्रूयन्ते। एवञ्च तस्मात् पदात् तस्य अर्थस्य बोधः भवति इत्युक्ते तद् अङ्गीकर्तुं शक्यते। परन्तु हरेव इति अस्ति वाक्यं, तत्र एङः पदान्तादति इति पूर्वरूपम् आगतं विद्यते। तर्हि हरेव इति तावत् प्रयुज्यते। तर्हि अव इत्येव अस्माभिः अनुभूतं, केवलं व इति नानुभूतं। हरेव इत्यत्र तावत् अकारस्य किम् एङः पदान्तादति इति पूर्वरूपं तत्र आगतं। तादृशसन्दर्भे तादृश हरेव इत्यादि वाक्यात् अर्थबोधः न स्यात् तव पक्षे। कस्य पक्षे? वाक्यस्य वाक्यार्थे शक्तिः इति येन नाङ्गीक्रियते, पदशक्त्या एव सर्वत्र निर्वाहः भवति इति यैः उच्यते, तेषां पक्षे हरेव इत्यादि वाक्येभ्यः अर्थबोधः एव न स्यात्। परन्तु तथा अस्ति वा? न, अर्थबोधः अस्ति। यदि अर्थबोधः अस्ति, यदि शाब्दबोधः अस्ति, तर्हि शक्तिग्रहः अङ्गीकर्तव्यः। एवञ्च हरेव इति अस्य वाक्यस्य हे हरे मां पाहि इति तादृश अर्थे तस्य शक्तिः वस्तुतः गृहीता इति वक्तव्यम्। हरेव इति अस्य वाक्यस्य एतादृश अर्थे शक्तिः विद्यते इति कश्चन शक्तिग्रहः अङ्गीकर्तव्यः। अङ्गीकृते एव
शब्दबोधः तावत् हरेव इत्यस्मात् भवति इति अङ्गीकर्तुं शक्यते। परन्तु विपरीततया चिन्तयतु, फलं दृष्ट्वा तत् कार्यानुमानम् इत्युक्ते हरेव इत्यादिभ्यः शब्दबोधः भवति तर्हि हरेव इति वाक्यस्य तस्मिन् अर्थे शक्तिः अपि ग्राह्या। शक्तिग्रहः वाक्यस्य वाक्यार्थे शक्तिः अङ्गीकर्तव्या एव इति एवं हरेवेत्यादि पूर्वमया एतदुक्तं वा एतादृश अन्यथा उक्तं वा हरेवेत्यादि दृष्ट्वा च वाक्यस्फोटं विनिश्चिनु तावत्पर्यन्तं पाठितम्। तदनन्तरं सः किं पृच्छति, अर्थे विशिष्य सम्बन्धाग्रहणं चेत् समं पदे। परन्तु तादृश अर्थे तस्य वाक्यस्य शक्तिः विद्यते इति ग्रहणं नास्ति। यद्यपि तत्र शाब्दबोधस्थले वाक्यात् वाक्यार्थबोधः जायते, तथापि शक्तिग्रहसन्दर्भे वाक्यस्य वाक्यार्थे शक्तिः न गृह्यते किल इति सः पृच्छति। अर्थे इत्युक्ते वाक्यार्थे विशिष्य सम्बन्ध अग्रहणं चेत् सम्बन्धस्य ग्रहणं विशिष्य नास्ति, विशेषरूपेण। विशिष्य इत्युक्ते तत्र गामानय अथवा हरेव इति कश्चन प्रयुङ्क्ते। इदानीं यस्य शक्तिग्रहः भवति सः हरेव इति, हरे इति मास्तु, हरेव इति सम्पूर्णस्य अस्य वाक्यस्य अस्मिन् अर्थे सम्बन्धः विद्यते इति तादृशरीत्या शक्तिं न गृह्णाति सः। हरे इति पृथक् पदस्य हरिसम्बोधनरूपे अर्थे शक्तिः विद्यते। अव इति पृथक् पदस्य रक्षणरूपे अर्थे शक्तिः विद्यते इति एवमेव गृह्यते। त्वदुक्तरीत्या विशिष्य नाङ्गीक्रियते। विशिष्य इत्युक्ते तत्र संसर्गरूप अतिरिक्तांशेन साकं अथवा अतिरिक्तांशे शक्तिः न गृह्यते। पदशक्त्या एव निर्वाहः इति तद् अभिप्रेत्य सः पृच्छति। अर्थे विशिष्य सम्बन्धाग्रहणम् इति यदि सः निराकुर्यात् अमुं पक्षं, तर्हि अयं श्रवः पदेपि इति वदति चेत् समं पदे इत्युक्ते कदा, यदि केवलं पदशक्तिः अङ्गीक्रियते तर्हि तवापि वाक्यार्थः इति कश्चन पदार्थः, वाक्यार्थः इति कश्चन अंशः त्वयापि अङ्गीकर्तव्यः किल। मया तावत् केवलं तत्र पदार्थबोधेनैव मम जीवननिर्वाहः, वाक्यार्थबोधः इति कश्चन अंशः मम जीवने एव नास्ति इति यः पदशक्तिवादम् अङ्गीकुरुते सोऽपि वक्तुं न शक्नोति। तर्हि वाक्यार्थः तव अपेक्षते, परन्तु पदस्य एव पदार्थे शक्तिः विद्यते, सा एव शक्तिः गृह्यते इति यदि उच्यते, तर्हि तवापि यस्य पदशक्तिग्रहः जातः तस्य वाक्यार्थबोधः कथं भवेत् इति प्रश्ने त्वयापि कोऽपि उपायः वक्तव्यः। अतिरिक्तांशस्य ग्रहणे, अतिरिक्तांशे पदस्य केनापि प्रकारेण सम्बन्धः त्वया वक्तव्यः। स एव प्रकारः ममापि अस्तु इति वदति। तदेव इदानीं ननु वाक्यार्थस्य अपूर्वत्वात् सः पृच्छति। वाक्यार्थः कीदृशः? अपूर्वः इत्युक्ते, अपूर्वः इत्युक्ते पदानां ये अर्थाः तेभ्यः अर्थेभ्यः पृथग्भूतः कश्चन अर्थः अनुभूयते वाक्यार्थे। वाक्यार्थस्य अपूर्वत्वात्, अपूर्वत्वात् इत्युक्ते तस्मिन् वाक्यार्थे पदस्य शक्तिः नास्ति, एवञ्च सः अंशः अपूर्वः एव। अपूर्वः कुत्र? शाब्दबोधस्थले एव सः अपूर्वः अनुभूयते। एवञ्च कथं तत्र शक्तिग्रहः शक्तिग्रहः इत्युक्ते एवम् अयम् अभिप्रायः। पृथक् पृथक् वदामि, सर्वम् एकीकृत्य वदतु। पश्यतु, यदा पदस्य पदार्थे शक्तिः गृह्यते तस्मिन् सन्दर्भे अतिरिक्तः अंशः नासीत्।
केवलं पदस्य पदार्थे सम्बन्धः शक्तिः इति यदा गृह्यते तदानीम् इदानीं पश्यतु वाक्ये यः अतिरिक्तः अंशः अनुभूयते सः किं रूपः इति पृष्टे अनुभूतानां बहूनां पदार्थानां मध्ये सम्बन्धाः सन्ति किल ते एव अतिरिक्तत्वेन गृह्यन्ते ते अर्थाः कदा प्राप्नुवन्ति तेषां कदा प्रसक्तिः इति पृष्टे केवलं पदार्थ अनुभववेलायां ते न भवेयुः एकस्य पदार्थस्य यदा अनुभवः तदानीं ते न प्राप्ताः कदा ते प्राप्नुवन्ति बहवः पदार्थाः यदा अनुभूयन्ते तदानीमेव तेषां पदार्थानां मध्ये सम्बन्धकल्पनार्थमेव अथवा सम्बन्धत्वेन एव ते अर्थाः प्राप्ताः एवञ्च ये अर्थाः अप्राप्ताः तेषु शक्तिः नाङ्गीकर्तुं शक्यते कदा पदशक्तिग्रहस्थ न भासते सत्यम् एव इति वादः अन्ते अयं वदेत् तत्सर्वम् असाधु इति वदेत् यदा वाक्य शक्तिग्रहसन्दर्भे अपि विपरीततया वयं वदामः ते अन्यथा वदन्ति पदात् वाक्यं प्रति ते आगच्छन्ति वैयाकरणाः वाक्यात् पदं प्रति गच्छन्ति इति भेदः अस्ति व्यवहारस्थले वाक्यमेव वाक्यानां प्रयोगः एवञ्च यदा शक्तिग्रहः इति यः सन्दर्भः उच्यते तदानीं कस्य कस्मिन् अर्थे शक्तिः विद्यते इति गृह्यते इति पृष्टे प्रप्रथमं श्रुतस्य वाक्यस्य अनुभूते वाक्यार्थे एव शक्तिः इत्येवमेव अङ्गीक्रियते एवञ्च इति अन्ते वदेत् वैयाकरणः वाक्यः एव प्रयुज्यते वाक्यार्थः एव अनुभूयते किञ्च वाक्यमेव जानाति तत्र विद्यमानानि अवान्तरपदानि न जानाति अयं त्वया यथा वा इदानीम् उच्यते एकस्मात् पदात् यदा केवलम् एकः पदार्थः अनुभूयते तदानीम् अतिरिक्तांशः कश्चन अप्राप्तः इति कृत्वा अप्राप्ते अर्थे कथं वा शक्तिं कल्पयितुं शक्नुमः इति तादृशरीत्या त्वया पृच्छ्यते किल अयमेव प्रश्नः वैयाकरणैः पदविषये पृच्छ्यते यदा वाक्यम् अनुभूयते इत्युक्ते शृणोति सः बालकः वाक्यं शृणोति अव्युत्पन्नः बालकः वाक्यं शृणोति तदानीं वाक्यमपि वाक्यत्वेन न जानाति तत्र ध्वनिसमूहत्वेन एव जानाति तदानीं तत्र अवान्तरवाक्यानि कानिचन सन्ति इत्येव अयं न जानाति अवान्तरपदानि सन्ति इत्येव अयं न जानाति यदि न जानाति तर्हि तस्य पदस्य पदार्थे शक्तिः इति कथं वा ज्ञातुं शक्यते एवञ्च अर्थविषये येभिः अतिरिक्तः कश्चन अर्थः अप्राप्तः एवञ्च अप्राप्ते अर्थे कथं वा शक्तिं ग्रहीतुं शक्नुयात् इति पृच्छ्यते अयं पदमेव न ज्ञातवान् तर्हि पदार्थनिरूपिता शक्तिः पदे अस्ति इति कथं वा जानीयात् इति पृच्छति वैयाकरणः तावदेव वाक्यार्थस्य अपूर्वत्वात् कथं तत्र शक्तिग्रहः इत्युक्ते यः अपूर्वः नाम संसर्ग इदानीं नास्ति इत्यर्थः कुत्र शक्तिग्रहसन्दर्भे नास्ति सः यः पदार्थः नास्ति अविद्यमाने पदार्थे शक्तिं गृह्णीयाद्वा इति अवहेलनया पृच्छति सः कथं तत्र शक्तिग्रहः इत्याशङ्क्य आह अर्थ इति वाक्यस्य इति शेषः वाक्यस्य अर्थे इदानीं कारिकायाम् अर्थे इति विद्यते किल वाक्यस्य अर्थे वाक्यार्थे विशिष्य शक्त्यग्रहणं चेत् तर्हि पदेपि तत्समम् इत्युक्ते सः प्रश्नः समः भवति तव पक्षे तर्हि अस्माभिः एवं चिन्तनीयं
तेषां पक्षे वैयाकरणैः प्रश्नद्वयं क्रियते परन्तु अत्र एकः एव प्रश्नः भवतु इत्युक्ते तवापि पदस्य पदार्थांशे एव शक्तिः अङ्गीकर्तव्या तर्हि वाक्यशब्दबोधस्थले तावत् अतिरिक्तः कश्चन अर्थः अनुभूयते तस्मिन् अर्थे यः अतिरिक्तः अन्वयांशः शब्दबोधस्थले अस्ति सः अपूर्वः इति कारणात् तत्र पदस्य शक्तिः अस्ति इति त्वया न कल्पयितुं शक्यते न कल्प्यते परन्तु केन प्रकारेण तत्र सः अर्थः प्राप्नुयात् इत्युक्ते अन्वयांशः प्राप्नुयात् इति तैः उच्यते अत्र प्रश्नः कथमस्ति इत्युक्ते पदे एव इदानीं पश्यतु संसर्गांशे भानम् इति पक्षम् अङ्गीकृत्य उपरि पङ्क्तिः नास्ति उपरि पङ्क्तिः कथम् अस्ति इत्युक्ते सः एवं वदति किमिति वदति शक्तिग्रहस्थले पदस्य पदार्थे एव शक्तिः इति तथा एव गृह्णाति अतिरिक्तांशे शक्तिः नास्ति परन्तु पदे एव अन्वयांशे शक्तिः इति पक्षेपि अवगतं वा इति पक्षेपि अन्वयांशे शक्तिः कुत्र पदे एव एवञ्च अयं कश्चन अन्वयः संसर्गः सत्यं वाक्यस्थले यः संसर्गः अपूर्वः अनुभूयते तस्मिन् अर्थे तस्मिन् अंशे पदस्य एव शक्तिः विद्यते तस्मिन् सन्दर्भे इदानीं त्वया तावत् संसर्गविधया इति एवञ्च तादृश अर्थं तादृश अन्वयांशं तावत् पदं न बोधयति अपि तु संसर्गमर्यादया सः अंशः प्राप्तः भासते प्राप्तः इत्युक्ते भासते इति सः त्वया यः इदानीम् उच्यते पक्षः सः अन्यः इदानीं ग्रन्थे कथम् अस्ति अन्वयांशे शक्तिः कुत्र विद्यते सत्यं कुत्र विद्यते कस्मिन् सन्दर्भे वाक्यप्रयोगस्थले एवञ्च अननुभूतः यस्य तावत् कदाचित् काचन शक्तिः विद्यते न विद्यते सा शक्तिः प्रकारान्तरेण अन्यदा प्राप्नोति विद्यते एव तदर्थं किञ्चित् उच्यते पदे एव अन्वयांशे शक्तिः पदे इति उच्यते अन्वयांशे पदस्य एव शक्तिः इत्युक्ते अत साधु स्यात् अन्वयांशे इत्युक्ते अतिरिक्ते वाक्या अंशे पदे इत्युक्ते नाम एतेषां तावत् शक्तिः पदेव वर्तते सत्यं न परन्तु अन्वयांशे इति तत्रापि सप्तमी विद्यते किल अतः अन्वयांशे तत्रापि सप्तमी विद्यते किल अतः उक्तवान् अथवा अन्वयांशे इत्युक्ते अन्वयांशनिरूपिता अन्वयांश तत्र सप्तम्याः निरूपितत्वम् अर्थः इति वक्तव्यं वदन्ति वा ते भवतु एवञ्च अन्वयांशे इत्युक्ते अन्वयांशनिरूपिता शक्तिः पदे पदे कदा तत्र पदशक्तिग्रहस्थाने न अपि तु शाब्दबोधवाक्यश्रवणेन या उपस्थितिः तस्याम् अविद्यमाना शक्तिः शक्तिग्रहसन्दर्भे अविद्यमाना शक्तिः शाब्दबोधस्थले अङ्गीक्रियते इति पदनिष्ठत्वेन अङ्गीक्रियते इति अङ्गीकृत्य अयं वादः अवगतं वा पदे एवं वद ते किं वदेयुः एवम् अस्माकं पक्षः एव नास्ति इति वदेयुः भवतु ग्रन्थे एवं विद्यते पदे एव अन्वयांशे शक्तिः इति पक्षेपि तद्ग्रह असम्भवः तुल्यः तर्हि तद्ग्रह असम्भवः कः शक्तिग्रह सन्दर्भे पदात् केवलं पदार्थे पदस्य शक्तिः विद्यते इत्येवमेव ग्रहः विद्यते
पदशक्तिग्रहस्थले तथा न भवति। तर्हि अयं प्रश्नः तवापि भवति। एवञ्च अयं यत्रोभयोः समो दोषः इति एकः न्यायः नैकः पर्यनुयोक्तव्यः तस्मिन् दिने उक्तं किल तादृगर्थविचारणे यश्चोभयोः समो दोषः परिहारस्तयोः समः इति न्यायेन तत्र उपरितनपङ्क्तिः नैकः पर्यनुयोक्तव्यः तादृगर्थविचारणे इति अस्ति। पर्यनुयोगः एवञ्च उभयोः अपि पक्षयोः दोषः समः वा तर्हि अयम् अंशः त्यज्यताम्। अन्यः दोषः वक्तव्यः न प्रष्टव्यम् इत्यस्य एतादृशस्य तव एका रीतिः विद्यते मम अन्या रीतिः विद्यते तां रीतिम् अनुसृत्य त्वया उत्तरं दीयते मम रीतिम् अनुसृत्य मया उत्तरं दीयते तर्हि तावत् अयम् अंशः त्याज्यः। अन्यमंशं यत्र तावत् उभयोः समत्वं विद्यते तादृश अंशमादाय वादः कर्तव्यः इति वादे काचन परिपाटी विद्यते। एवञ्च इदं त्यज्यताम्। तदनन्तरम् अवगतं वा तुल्यः इत्यस्य एवम् अर्थः। पुनः यदि च पदशक्तिः पदार्थांशे ज्ञाता अन्वयांशे च अज्ञाता उपयुज्यते इति कुब्जशक्तिवादः तर्हि किञ्चित् अन्यथा वदति। पूर्वस्मात् कश्चन भेदः विद्यते सा विद्यते परं पश्यतु इतः पूर्ववाक्ये तावत् एवं पृष्टम् इत्युक्ते शक्तिग्रहस्थले तावत् पदार्थनिरूपिता शक्तिः पदे विद्यते इत्येव ज्ञायते। अन्वयांशविशिष्टपदार्थनिरूपिता शक्तिः विद्यते इति न गृहीतं। तथापि शाब्दबोधस्थले अन्वयांशविशिष्टपदार्थनिरूपिता शक्तिः पदे विद्यते इति अङ्गीकर्तव्यम्। अङ्गीकरणादेव पदात् किं पदार्थप्रकारक अन्वयांश विशेष्यकबोधः भवति इत्येवं वक्तव्यम् इति सः यदि वदेत् तर्हि सः एव प्रकारः ममापि अस्तु इति तादृशरीत्या प्रथमवाक्यम्। इदानीम् अन्यथा वदति सः किञ्चित् कश्चन भेदः किमित्युक्ते ननु पदार्थनिरूपिता शक्तिः एव पदे विद्यते अतिरिक्तांशनिरूपिता शक्तिः पदे नास्ति। यद्यपि अतिरिक्तांशनिरूपिता शक्तिः पदे नास्ति तथापि अज्ञाता इत्युक्ते अन्वयांशनिरूपिता शक्तिः पदे विद्यते इति न ज्ञाता। एवञ्च अज्ञाता अपि शक्तिः तत्र शाब्दबोधसन्दर्भे उपयुक्ता भवति इत्युक्ते यद्यपि शक्तिः अस्ति इति न ज्ञातं तथापि तस्मादेव तादृश अर्थबोधः भवति इति अङ्गीक्रियते। अस्य तावत् कुब्जशक्तिवादः इति। कुब्जशक्तिवादः नाम कः इति अत्र निर्दिष्टम्। हृदयं यदि वा पृष्ठम् उन्नतं क्रमशः सरुक् क्रुद्धो वायुर् यदा कुर्यात् तदा तं कुब्जमादिशेत्। कुब्जः नाम कः इत्युक्ते कस्यचित् हृदयम् उन्नतं भवति ग्रीवा कण्ठः इत्येतत् सर्वं पृष्ठतः भवेत्। अयमपि कश्चन कुब्जः। कस्यचित् पृष्ठम् उन्नतं भवेत्। हृदयं यदि वा पृष्ठम् उन्नतं तर्हि वायुः किं भवेत् सरुक् वायुः यदा गच्छेत् यदा कुर्यात् तर्हि वायुः गमनकाले सर् इति गच्छेत् किल। यतः तत् हृदयं वा पृष्ठं वा उन्नतं विद्यते इति कारणात् वायुः स एव जानाति वेगेन यदा वायुः हृदयं वा पृष्ठं वा स्पृशति सर् इति एवं रीत्या कश्चन शब्दः भवेत्। तादृशस्य किं नाम कुब्जः इति नाम। हृदयं यदि वा पृष्ठम् उन्नतं क्रमशः सरुक् क्रुद्धो वायुर्यदा कुर्यात् तदा तं कुब्जमादिशेत् इत्युक्तलक्षणः कुब्जः। तर्हि कुब्जः यद्यपि विकृताङ्गः विद्यते इति कारणात् किमपि कर्तुं न शक्नुयात् इति न। सः स्वकीय नेत्रादिना कार्यं कर्तुं शक्नुयात्
इत्युक्तलक्षणः कुब्जः यथा विकृताङ्गेन किञ्चित् कर्तुम् अशक्तः अविकृतेन चक्षुरादिना कार्यं कर्तुं समर्थश्च। एवञ्च इदानीं पश्यतु, कार्यम् इति एकं स्वीकुरु, कार्यम् इति सामान्यतया स्वीकुरु, कीदृशं कार्यम् इति तथा नैव स्वीकुरु। शास्त्रकाराः एवं वदेयुः, तदानीं कदाचित् सामान्यतया यः व्यवहारः तं व्यवहारम् आदाय स्वकीयकार्यं साधयेयुः। कदाचित् तावत् कार्यविशेषमादाय एतत् कार्यविशेषः न भवति इति वादं कुर्युः। इदानीं कीदृशम् उदाहरति इत्युक्ते, कार्यम् इति किञ्चित्, सः विकृताङ्गः, विकृताङ्गमादाय कार्यं कर्तुं न शक्नुयात्, परन्तु तस्यैव चक्षुः विद्यते, चक्षुरादिभिः कार्यं कर्तुं शक्नुयात्। इदानीं त्वया न प्रष्टव्यं किमिति, विकृताङ्गेन यादृशं कार्यं कर्तुं न शक्नोति तादृशमेव कार्यं तावत् चक्षुरादीनि आदाय करोति इति न इति तादृशविचारः नास्ति। अथवा चक्षुरादिभिः यत्कार्यं साध्यते तत्कार्यमेव सः कुब्जेन विकृतेन अङ्गेन करोति नैव करोति इति तादृशरीत्या वादः न पुरिञ्जा टक्कुनु पोट्टु पोयिण्डे इरुपायवा वाक्यं पारु। यथा विकृताङ्गेन किञ्चित् कर्तुम् अशक्तः अविकृतेन चक्षुरादिना कार्यं कर्तुं समर्थश्च, तद्वत् अत्र यद्यपि इदं पदं पदार्थे एव शक्तम् अन्वयांशे न शक्तम् अन्वयांशे अशक्तमपि एतत् पदं न अन्वयांशे अज्ञाता अपि इयं शक्तिः इत्युक्ते पदनिष्ठा शक्तिः पदार्थेन ज्ञाता भवति पदे, तस्मिन्नेव पदे पदार्थनिरूपितत्वेन ज्ञाता अस्ति सा शक्तिः कुत्र वाक्यात् यः वाक्यार्थबोधः भवति तत्र यः अन्वयांशः तादृश अंशं साधयितुं शक्नुयादेव। एवञ्च त्वया कथं तत्र दृष्टान्तदार्ष्टान्तिकयोः कः सम्बन्धः इत्युक्ते, इदानीं वाक्यात् यः वाक्यार्थांशः इत्युक्ते अन्वयांशः विद्यते, तम् अन्वयांशं साधयितुं तादृश अन्वयांशनिरूपिता शक्तिः तस्मिन् वाक्ये न ज्ञाता इति कारणात् अज्ञाता सा शक्तिः तम् अर्थम् अवगच्छसि वा? वाक्या अन्वयांशं बोधयितुं यद्यपि न शक्नुयात् तथापि तस्मिन्नेव पदे विद्यमाना अन्या काचन शक्तिः विद्यते किल। एवञ्च इदं पदं स्वनिष्ठं तां शक्तिमादाय यथा सः कुब्जः स्वनिष्ठं दर्शनशक्तिमादाय कार्यं साधयति, स्वनिष्ठं तत्र अविकृताङ्गमादाय कार्यं कर्तुं न शक्नोति। किं कारणम्? अङ्गस्य विकृतत्वात् अविकृतत्व अभावात्, तथापि चक्षुरादीनि आदाय कार्यं साधयति। तथा एव इदं पदं स्वनिष्ठां शक्तिं, कीदृशशक्तिम् इत्युक्ते पदार्थनिरूपितां शक्तिमादाय अन्वयांशनिरूपितशक्तिम् आदाय यम् अन्वयांशं बोधयितुं न शक्नोति। किं कारणं? तस्याः शक्तेः अभावात्। तथापि तत्कार्यं शक्त्यन्तरमादाय कुर्यादेव यथा वा कुब्जः। केन किमपि उदाहर्तव्यं तत्र। कुब्जः स्वयं कर्तुं न शक्नोति, तथापि चक्षुः दृष्ट्वा किमपि उदाहर्तव्यं. இந்த அவனோட முதுகுனால பண்ண முடியாது, கண்ணுனால அப்பா அது வருதுன்னு ஒன்று ஒதுங்கிடுறான், காற்று வருதுன்னு ஒதுங்குறான், இல்லை வேறு யாராவது கூப்பிட்டு பண்ணுன்றான், ஏதோ ஒன்று. एवञ्च कुब्जशक्तिवादः, कुब्जः तस्य शक्तिः शक्तिमादाय यथा वा सः कार्यं साधयति इति तादृशदृष्टान्तमादाय यदि त्वया उच्यते तर्हि सः वादः कुब्जशक्तिवादः। तर्हि कुब्जशक्तिवादः यदि त्वया अङ्गीक्रियते तर्हि ममापि तत् अङ्गीक्रियताम् इति वदति।
कुब्जशक्तिवादस्तदा ममापि वाक्यस्य शक्तिः अज्ञाता एव उपयुज्यते इति वादाभ्युपगमः तुल्यः इति भावः समाप्तम्। ननु वृद्धव्यवहारं पश्यतः मनसा पदार्थवत् वाक्यार्थेऽपि तद्ग्रहः इति चेत् तुल्यमित्याह लक्षणात् इति। वृद्धव्यवहारं पश्यतः मनसा पदार्थवत् वाक्यार्थेऽपि तद्ग्रहः इति चेत् तन लक्षणादधुना चेत् तत् पदेर्थेत्यस्तु तत् तथा। वृद्धव्यवहारं पश्यति कश्चन मनसा पदार्थवत् वाक्यार्थेऽपि तद्ग्रहः इति चेत् तुल्यमित्याह। किमर्थम् एवं रीत्या पदविन्यासः इति न जाने। तत्र पदार्थवत् वाक्यार्थेऽपि पदार्थे इव वाक्यार्थेऽपि तद्ग्रहः शक्तिग्रहः। वस्तुतः एकं सम्पूर्णम् अखण्डं वाक्यं प्रयुज्यते, बहवः अर्थाः अपि व्यवहारसम्बद्धाः अर्थाः अनुभूयन्ते। तर्हि पदार्थवत् वाक्यार्थेऽपि तद्ग्रहः। पदार्थे पदस्य यथा वा शक्तिः तद्वत् गृह्यते, तद्वत् वाक्यस्य वाक्यार्थे शक्तिः इति चेत् वृद्धव्यवहारं पश्यतः मनसा पदार्थवत् वाक्यार्थे मनसा वस्तुतः सः एतत् वाक्यस्फोटः इति एकः ग्रन्थः तत्र विवृणोति नागेशः। वस्तुतः सः पश्यति दर्शनमात्रादेव तस्य शक्तिग्रहः न भवति, तदनन्तरं तावत् एनं सर्वमपि अनुभवं सः स्मरति। अनेन किं प्रयुक्तं गामानय इति एकः शब्दः प्रयुक्तः। स्वयं स्मरति अयं शिशुः। तदानीं तत्र व्यवहारे के पदार्थाः सम्बद्धाः सर्वमानय गामानय। तस्मिन् व्यवहारे कश्चन तिर्यक्जन्तुः अस्ति, कश्चन प्रयोज्यवृद्धः अस्ति। सः तावत् एतत् शब्दश्रवण अनन्तरम् अन्यस्मात् स्थानात् एनं तिर्यक्जन्तुम् आनीतवान् भवतु। गां बधान इति द्वितीयं वाक्यं स्मरति। तदनन्तरं तस्मिन् सन्दर्भे ये अर्थाः अनुभूताः इति तान् स्मरति सः। तदनन्तरम् उभयोः तोलनं करोति। एवञ्च मनसा एव तोलनं कृत्वा तत्रापि गामानय गां बधान गां गाम् इति तुल्यः शब्दः श्रुतः। उभयत्रापि व्यवहारे तिर्यक्जन्तुः सम्बद्धः। तर्हि गां गाम् इत्युक्ते सः जन्तुः तिर्यक्जन्तुः इति एवं गृह्णाति। एवञ्च अयं वाक्यार्थेऽपि भवतु इति मनसा एव सः गृह्णाति इत्युक्ते मनसा वाक्यार्थेऽपि वाक्यस्य शक्तिः इति गृह्यताम् इति। परन्तु अत्र पदविन्यासः किमर्थम् एवम् अस्ति इति न स्फुरति भवतु। ननु वृद्धव्यवहारं पश्यतः मनसा पदार्थवत् इत्युक्ते पदार्थे इव इत्यर्थः। वाक्यार्थेऽपि तद्ग्रहः इति चेत् तुल्यमित्याह लक्षणादिति। लक्षणं नाम मनसम्। अत्र लक्षणशब्दः मनःपरः। लक्ष्यते अनेन इति लक्षणं, तर्क्यते अनेन इति लक्षणं। केन तर्क्यते? तेन तर्कः केन क्रियते इत्युक्ते मनसा एव तर्कः क्रियते। अतः लक्षणम् इति शब्दः अत्र मनःपरः। लक्षणादिति नाम लक्ष्यते तर्क्यते अनेन इति लक्षणं। लक्षणं नाम मनः। तस्मात् इत्युक्ते मनसः। एवञ्च मनः कारणत्वेन यदि स्वीकुर्मः कुत्र तत्र वृद्धव्यवहारं दृष्ट्वा वृद्धव्यवहारं चक्षुषा पश्यति, तदनन्तरं मनसि सर्वम् आनयति। मनसा किं निश्चिनोति इति पृष्टे पदार्थे पदस्य शक्तिः विद्यते
इति मनसा एव निश्चिनोति इति मनः एव तत्र कारणम् इति यदि वदामः तदेव मनः वाक्यार्थे वाक्यस्य शक्तिः इत्यपि ग्रहीतुम् उपकारकं भवति किल तद्वदति अपि पदं पदपदोत्तरं बोध्यम् अपि इति पदं कुत्र अस्ति लक्षणादधुना चेत् तत् पदेर्थेप्यस्तु तत् तथा तत्र मुद्रणदोषः पदेर्थेत्यस्तु इति विद्यते पदेर्थेप्यस्तु अपि अस्तु एवञ्च अर्थे अपि इति विद्यते किल तत्र अपि शब्दः पदे इत्यत्र योजनीयः तत् पदेपि अस्तु इति योजना तेन किम् अपि पदं पदपदोत्तरं बोध्यम् अवगतं वा अवगतं न कारिकायाम् अपि इति एकं पदं विद्यते वा न वा विद्यते तत्पदं कस्मात् परत्र विद्यते अर्थे इत्यस्मात् परत्र अपि शब्दः विद्यते तत्तावत् पदे इति पदादनन्तरं भवतु एवञ्च क्रमभेद अन्वयक्रमः अर्थेपि इति मास्तु पदेपि लक्षणात् अधुना चेत् तत् पदेपि अवगतं वा इदानीम् अत्र आगच्छ अपि पदं पदपदोत्तरं बोध्यं पदेपि लक्षणात् तद्ग्रहः चेत् तर्हि अस्तु वाक्येपि इदानीम् अवगतं मया सः किं वदति ननु पदे तत्र तत्र अन्वयांशनिरूपिता शक्तिः पदे अस्ति इति सः कदापि नाङ्गीकरोति करोति वा नाङ्गीकरोति तथापि शाब्दबोधस्थले यद्यपि शक्तिग्रहस्थले अन्वयांशनिरूपिता शक्तिः पदे अस्ति इति सः नाङ्गीकरोति तथापि शाब्दबोधस्थले अन्वयांशनिरूपिता शक्तिः पदे अस्ति इति मनसा सः निश्चिनोति इति यदि एते वादाः तेषां ग्रन्थे सन्ति वा न वा इति न जाने तथापि अत्र पूर्वपक्षिणा उच्यते पूर्वपक्षी नैयायिकः अपि भवितुमर्हति अथवा नैयायिकत्वेन नैयायिकानाम् एकदेशीमतमपि भवितुमर्हति अथवा यदि भाविकाले केनचित् नैयायिकेन एवम् उच्यते तर्हि तस्य इदम् उत्तरम् इति तादृशरीत्यापि भवितुमर्हति एवञ्च एतेषां पूर्वपक्षस्थाने एते वादाः सन्ति तावदेव सत्यम् एवञ्च तेषाम् अन्यः उपायः कः यद्यपि अन्वयांशनिरूपिता शक्तिः पदे अस्ति इति नाङ्गीक्रियते एवञ्च शक्तिग्रहः केवलं तावत् पदार्थनिरूपिता शक्तिः पदे विद्यते इत्येवमेव शक्तिः गृह्यते तथापि शाब्दबोधस्थले अन्वयांशः अनुभूतः इति कृत्वा मनसा अन्वयांशनिरूपिता शक्तिः पदे विद्यते यद्यपि அதாவது சட்டியில் இருந்தால் தானே ஆப்பையில் வரும்னார் சட்டியில் இல்லாட்டினாலும் எனக்கு ஆப்பையில் வரும்டா சட்டியில் இருக்கிறதுன்ற சக்தி கிரகம் ஆப்பையில் வர்றதுன்னு சாப்தபோதம் சட்டியில் இல்லாட்டினாலும் எனக்கு ஆப்பையில் வரும்டான்றான் இதெல்லாம் பிரகாரம் சொல்கிறான் அப்படின்னு நீ மனசை வச்சு மனஹா காரணத்வேன ஸ்வீகிருத்திய अन्वयांशनिरूपिता शक्तिः शाब्दबोधस्थले पदे अस्ति इति यदि अङ्गीक्रियते तर्हि वाक्यार्थविषयेपि अङ्गीक्रियताम् एवञ्च मम कः त्वया किं निराक्रियते वाक्यं वाक्यार्थः वाक्यार्थनिरूपिता शक्तिः वाक्ये विद्यते इति एवं किञ्चित् नाङ्गीकर्तव्यमिति आग्रहः विद्यते किल एवञ्च तन्निराकरणे ये हेतवः त्वया उच्यन्ते ते हेतवः तवापि भवन्ति तव पक्षे ये उपायाः सन्ति ते उपायाः अत्रापि भवन्तु नाम अवळदां पुरिञ्जिता पदेपि लक्षणात् प्रिदा तद्ग्रहश्चेत् पदेपि लक्षणात् तद्ग्रहः मनसा तादृशग्रहः भवति इति चेत् तर्हि अस्तु वाक्येपि एवं भवतु अन्वयांशरूपस्य अर्थस्य बोधकत्वं पदे भवति वा तद् वाक्ये वक्तुं शक्यते सत्यम् अन्ते सः किं वदति तव पक्षं श्रुत्वा तदनुरोधेन मया एतावत् पर्यन्तं किं समाधानानि उक्तानि
वस्तुतः तव पक्षः एव न घटते इति अन्ते वदति। वस्तुतस्तु समुदितार्थे विशिष्टवाक्यस्यैव प्रथमं तद्ग्रहः। त्वया किं कीदृश अभिमानेन उच्यते? वाक्यमेव प्रथमं शिशुः शृणोति, वाक्यार्थमेव शिशुः अनुभवति, एवञ्च अनुभूते पदमेव शिशुः प्रथमम् अनुभवति। तेषां पक्षः पदार्थमेव अनुभवति, पदार्थे अनुभूते पदार्थे अथवा अनुभूतपदार्थनिरूपिता शक्तिः पदे विद्यते इति एवमेव सः गृह्णाति इति त्वया उक्तं। तदपि अङ्गीकृत्य तस्मिन् पक्षे मया खण्डनानि अथवा अनुपपत्तयः एतावत्पर्यन्तम् उक्तानि, परन्तु तत्सर्वम् असत्। प्रप्रथमं किं सिद्धं? वाक्यार्थः एव सिद्धः, वाक्यमेव सिद्धम्। अतः वाक्यार्थे इत्युक्ते पदार्थः इति यः अंशः त्वया उच्यते, अतिरिक्तांशः इति यः त्वया उच्यते, तद्विशिष्टांशे एव, तद्विशिष्टवाक्यार्थे एव, तद्विशिष्ट अर्थसमुदाये एव तस्य वाक्यस्य शक्तिः विद्यते इति एतदेव प्रथमम् अङ्गीकर्तव्यम्. ஏன்னா உனக்கு ஒன்றும் கிடையாது, நீ எனக்கு ஒன்றும் கிடையாதுன்னு சொல்லிட்டு இருக்கியா நீ? உனக்கு பேசிக்கே இல்லை, நீ என்னமோ என்ன திட்டின்னு இருக்கிய, உனக்கு தான்டா பேசிக்கே இல்லைன்னார், எனக்கு எல்லாமே இருக்குன்னார். वस्तुतस्तु समुदितार्थे विशिष्टवाक्यस्यैव प्रथमं तद्ग्रहः। आवापोद्वाभ्यां परं प्रत्येकं तद्ग्रहः। आवापोद्वाप अनन्तरमेव एवञ्च पदम् इति एकं कदा सिद्ध्यति? आवापोद्वापाभ्यामेव पदं सिद्ध्यति। एवञ्च आवापः उद्वापः इति यदि एकः एतादृशः अंशः नास्ति तर्हि पदम् इति एकः पदार्थः लोके न सिद्ध्यति भोः। वाक्यं तावत् लोके सिद्धं विद्यते इति वदति। लोके कस्य प्रयोगः क्रियते? वाक्यस्यैव प्रयोगः क्रियते। आवापोद्वापाभ्यां परं, ताभ्यां केवलं, ताभ्यामेव प्रत्येकं पदसिद्धिः, तस्मिन् प्रत्येकस्मिन् पदे तद्ग्रहः, शक्तिग्रहः पदे। तद्ग्रहः इति बोध्यम्। इयमेव मीमांसकानां वेदान्तैकदेशिनां च गतिरित्याह। किमिति? सर्वत्रैव हि वाक्यार्थो लक्ष्य एवेति ये विदुः भाट्टास्तेऽपीत्थमेवाहुः ग्रहे गतिम्। अनन्तरं पश्यामः वा? श्रीगुरुभ्यो नमः।